इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् वसुर्वसुमना सत्यः तमात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः वसुः वसुमनाः सत्यः तमात्मा असंमितः तमः अमोघः पुण्डरीकाक्षः वृषकर्मा वृषाकृतिः इत्येवं नामानि। तत्र वसुरिति आद्यं नाम वसति इति वसुः इति विग्रहः किञ्चित् योजनीयं सर्वत्र वसति इति वसुः अन्यथा सर्वोऽपि वसति जन्तुः इति कृत्वा भगवतः कोऽपि विशेषो न स्यात्। अतः सर्वव्यापकः इत्यर्थे सर्वत्र वसति इति वसुः इति वक्तव्यं। वसनिवासे इति धातोः कर्तरि उप्रत्ययः उ इति प्रत्ययः वसुः इति शब्दः लभ्यते। अथवा वसुरिति आदित्यनाम वसूनामस्मि पावकः इति वर्तते। तदुपचारेण वसुस्वरूपत्वेन उपचारं कृत्वा वसुः इति नाम प्रयुक्तम् इति स्वीकर्तुं शक्यते। वसवे नमः। ततः परं वसुमनाः इति वर्तते। वसुमनाः वसुमनसौ वसुमनसः इत्येवं रूपाणि भवन्ति शब्दस्य। तत्रापि वसुशब्दः अस्ति। तत्र पूर्वोक्तरीत्या वसधातोः उप्रत्ययं कृत्वा वसुशब्दः स्वीकर्तव्यः। तस्य धनम् इत्यर्थं स्वीकुर्मः। वसु धनं तत् कथम् इत्युक्ते कर्तरि उप्रत्यये अन्यः अर्थः वसति इति वसुः। इदानीं करणे उप्रत्ययः तर्हि येन वसति तद् वसु। नपुंसकलिङ्गशब्दः वसु वसुनी वसूनि इति धनम् इत्यर्थो लभ्यते। धनं विना वासो न भवति इत्येवं येन वसति तद् वसु धनम्। वसुशब्दस्य धनम् इत्यर्थः। परन्तु धनम् इत्यर्थस्य प्रकृते उपयोगो नास्ति। अतः किञ्चिदिव लक्षणावृत्त्या मुख्यार्थं परित्यज्य प्रशस्तम् इत्यर्थः स्वीकर्तव्यः। वसुशब्दस्य प्रशस्तम् इत्यर्थः। तथा च वसु मनः यस्य सः वसुमनाः इति शब्दो लभ्यते। मनश्शब्दस्य प्रसिद्धं मनः इत्येव अर्थः। मनधातोः करणे अस्मिन् प्रत्यये मनश्शब्दः निष्पद्यते। प्रशस्तं मनः यस्य सः इत्यर्थे वसु मनः यस्य सः इति विग्रहे वक्तव्ये विग्रहे उच्यमाने वसुमनाः इति शब्दो लभ्यते। रागद्वेषादिरहितत्वेन प्रशस्तं मनः अस्य वर्तते इति भगवान् वसुमनाः इत्येवं शब्देन स्तूयते। वसुमनसे नमः। ततः परं सत्यः सत्यः इति अत्र बहुत्र उपनिषद्वाक्येषु परमात्मनि विशेषणतया सत्यशब्दः प्रयुक्तः। सत्यं ज्ञानमनन्तं ब्रह्म सत्यम् इत्यस्ति। तर्हि परमार्थस्वरूपम् इत्यर्थः। यस्य स्वरूपं नैव बाधितं भवति कदापि न बाध्यते तादृशं स्वरूपं सत्यम् इत्युच्यते। कालत्रयेऽपि यत् यस्य स्वरूपं न व्यभिचरति तत् सत्यम् इति भाष्यकारैः गीताभाष्ये उक्तम्। एवञ्च स एव अर्थः सत्यशब्दस्य। तस्मात् तेन सत्यशब्देन भगवतः स्तुतिः कर्तुं शक्यते। अतः सत्यः इत्युक्तम्। शब्दनिष्पत्तिः कथम् इत्युक्ते तत्र असुधातुः स्वीकर्तव्यः प्रथमतः। असुधातोरेव सत् इति शब्दः निष्पादनीयः। ततः परं तत्सु साधुत्वात् सत्यः इत्येवं यत्प्रत्ययः स्वीकर्तव्यः। सत् धातोः यत्प्रत्ययः सत्यः सत्यः इति लभ्यते। सत्याय नमः। ततः तमात्मा इति नाम। तमः तुल्यः आत्मा यस्य सः समात्मा इति विग्रहः। तमः आत्मा यस्य सः इत्येव। तमशब्दस्य तुल्यः इत्यर्थो वर्तते। परमात्मा इत्येव अर्थो वर्तते। उभयथा अपि स्वीकर्तुं शक्यते। परमात्मस्वरूपः इत्यपि तर्हि समात्मा इति शब्दस्य अर्थः अस्माभिः व्याख्यातुं शक्यते। तमशब्दः परमात्मपरः आत्मशब्दः स्वरूपपरः इत्येवं स्वीक्रियते चेत् समः आत्मा यस्य सः इत्युक्ते परमात्मस्वरूपः इत्येवम् अर्थो भवति। क्षम अवैक्लव्ये इति धातुः तत्र अच् प्रत्यये कृते समः इति लभ्यते। क्षमधातुः समः इति रूपं ततः निष्पद्यते। आत्मशब्दस्तु बहुवारम् उक्तः। अत सातत्यगमने इति धातोः मनिन् प्रत्यये आत्मा इति रूपं भवति। तमात्मा तमात्मने नमः। ततः असम्मितः इति अग्रिमं नाम। असम्मितः सम्मितो नाम परिच्छिन्नः। मितः मानेन
परिच्छिन्नः मितः इत्युच्यते। असंमितः सम्यक् मितः, असंमितः इत्युक्ते तस्य विपरीतं लभ्यते अपरिच्छिन्नः इति शब्दस्य अर्थो भवति। अपरिच्छिन्नः येन केनापि अपरिच्छिन्नः। त्रिविधाः परिच्छेदाः शास्त्रे प्रसिद्धाः। देशतः परिच्छिन्नत्वं, कालतः परिच्छिन्नत्वं, वस्तुकृतपरिच्छिन्नत्वम् इति। एतत् त्रिविधमपि परिच्छिन्नत्वं यस्य नास्ति सः अपरिच्छिन्नः असंमितः। असंमित इति शब्दः कथं भवति? माङ् माने इति धातोः कर्मणि कृतप्रत्यये मितः इति रूपम्। तम् इति उपसर्गयोजने संमितः। ततः परं नञ् समासः। न संमितः असंमितः। असंमिताय नमः। ततः परं तमः इति। तमः तस्य अर्थस्तु पूर्वोक्तरीत्या एव स्वीकर्तुं शक्यते। श्रमधातोः अच् प्रत्यये समः। तमाय नमः। अग्रिमम् अमोघः। अमोघः पुण्डरीकाक्षो इत्यत्र अमोघः मुह्यन्त्यस्मिन् इति मोघः निष्फलः इत्यर्थः। मोघशब्दस्य निष्फलः इत्यर्थः। निष्प्रयोजनः, यस्य प्रयोजनमेव नास्ति तादृशं वस्तु निष्फलम् मोघम् इत्युच्यते। मोघम् तस्य विपरीतम् अमोघम्। अमोघः इति पुल्लिङ्गशब्दः प्रकृते अपेक्ष्यते। जनाः यत्र सफलत्वबुद्ध्या मुह्यन्ति सः मोघः। मुह वैचित्ये इति धातुः। मुह वैचित्ये इति धातुः। ततः घञ् प्रत्ययः। अधिकरणार्थे घञ् प्रत्यये मया पूर्वोक्तरीत्या विग्रहः वक्तुं शक्यते। यस्मिन् जनाः प्रयोजनवत्वभ्रान्त्या मुह्यन्ति, वस्तुतः प्रयोजनं नास्ति, वस्तुतः प्रयोजनशून्ये यस्मिन् वस्तुनि प्रयोजनं भवति इति भ्रान्त्या जनाः मुह्यन्ति तद्वस्तु मोघः इति शब्देन उच्यते। न मोघः अमोघः तथा न भवति इति यः वर्तते सः अमोघः सफलः इति यावत्। भगवान् तु सत्यसङ्कल्पः इति वदामः। सत्यसङ्कल्पो यस्य सः सत्यसङ्कल्पः, यस्य सङ्कल्पस्तु सत्य एव भवति, निष्फलो न भवति इत्यभिप्रायेण इदं विशेषणं दीयते अमोघ इति। अमोघाय नमः। तदनन्तरम् अमोघः पुण्डरीकाक्षो। पुण्डरीकाक्षः पुण्डरीकाक्षः पुण्डरीकमिव अक्षिणी यस्य सः। अक्षिणी इति द्विवचनम् इति कृत्वा पुण्डरीके इव अक्षिणी इति वक्तव्यम्। पुण्डरीकमिव इति न, पुण्डरीके इव अक्षिणी यस्य सः पुण्डरीकाक्षः। अक्षु व्याप्तौ इति धातोः कर्मणि अण् प्रत्यये अक्षशब्दः लभ्यते, अथवा अशधातोः क्षि प्रत्ययः, तेन अक्षिशब्दः लभ्यते। यत्किमपि एकं स्वीकृत्य अत्र योजयितुं शक्यते। पुण्डरीकं कमलं। पुण्डरीकस्य अक्षः पुण्डरीकाक्षः इत्यपि एकः विग्रहः दृश्यते। तत्र पुण्डरीकस्य अक्षः नाम यः व्याप्नोति सः अक्षः। अशु व्याप्तौ इति धातोः निष्पन्नं रूपं चेत् अक्षो नाम व्याप्नोति इत्यर्थः। पुण्डरीकं व्याप्नोति। पुण्डरीकं व्याप्नोति इत्युक्ते पुण्डरीकवत् दृश्यते इत्येव अर्थः। तात्पर्यं तु तदेव। पुण्डरीकाक्षः इति शब्दस्तु निष्पादयितुं शक्यते। पुण्डरीकं नाम पद्मं। पुड्यते इति उडि धातोः कन् प्रत्ययः। ततः किञ्चित् निपातनं कृत्वा पुण्डरीकम् इति शब्दः निष्पादनीयः। पुण्डरीकं पद्मम् इत्यर्थः प्रसिद्धः। एवञ्च पुण्डरीकाक्षः। पुण्डरीकाक्षाय नमः। ततः परं वृषकर्मा। वृषकर्मा वृषः वृषशब्दस्तु पूर्वमेव उक्तः धर्मस्य पर्यायत्वेन प्रयुज्यते। वृषः धर्मः इति। वृषः कर्म यस्य सः। धर्मात्मकं कर्म इत्यर्थः। वृषः कर्म यस्य सः वृषकर्मा इति विग्रहो वक्तव्यः। वृषशब्दस्य धर्म इत्यर्थः। एवञ्च धर्मात्मकं कर्म यस्य सः, यस्य कर्म धर्मात्मकमेव भवति तादृशः भगवान् इत्यभिप्रायेण वृषकर्मा। वृषकर्मणे नमः। अनन्तरं वृषाकृतिः। तत्रापि वृषशब्दस्तु पूर्ववदेव। वृषो नाम धर्मः। आकृतिः इति कोऽर्थः? कृधातुः आ उपसर्गपूर्वक कृधातोः करणे कृतिन् प्रत्ययः आकृतिः। करणे कृतिन् प्रत्ययः। तर्हि कथं कर्तव्य विग्रहो वक्तव्यः? आक्रियते अनेन इति आकृतिः। आक्रियते अनया इति आकृतिः। आक्रियते इत्युक्ते स्पष्टीक्रियते, व्यक्तीक्रियते, निरूप्यते। आक्रियते अनेन अनया इति आकृतिः। आकारः शरीरम् इत्यर्थः। स्वरूपम् इत्यर्थः। स्वरूपं नाम बहिर्निरूपयितुं शक्यं स्वरूपं। सूक्ष्मस्वरूपं न स्थूलस्वरूपं। स्थूलस्वरूपमेव आकृतिः शब्देन उच्यते। आकृतिशब्देन यदस्माभिर्निर्वर्णयितुं शक्यते। वर्णनातीतं स्वरूपम् अन्यत् किञ्चित् भवति, तद् आकृतिशब्देन नोच्यते।
यदस्माभिः सम्यक् वर्णयितुं शक्यते तादृशं स्थूलं स्वरूपम् आकृतिशब्देन उच्यते। एवञ्च धर्मस्य आकृतिः धर्मस्य मूर्तरूपम् इत्यर्थः। भगवान् रामचन्द्रः रामो विग्रहवान् धर्मः इत्युक्तम् उक्तः। तर्हि विग्रहवान् इत्युक्ते शरीरं धर्म एव शरीरं स्वीकृत्य आगतः इव श्रीरामचन्द्रो वर्तते इति यथा स्तूयते तद्वदेव अत्रापि भगवान् नारायणः स्तूयते। धर्माकृतिः भगवान् इति। वृषस्य आकृतिरिव आकृतिः यस्य सः वृषाकृतिः इति लभ्यते। पदं वृषाकृतये नमः इत्येवं चतुर्थ्यन्तं प्रयोक्तव्यम्।